जय श्री कुलदेवता। हमारे जीवन की हर कठिनाई, हर पीड़ा और हर संकट के पीछे कभी कभी हमारे ही अज्ञान और भूलें छिपी होती हैं। कुल देवता जो पीढ़ियों से हमारे रक्षक हैं, उन्हीं के चरणों में आज हम क्षमा की प्रार्थना करते हैं। यह स्तोत्र न केवल हमारी गलतियों को क्षमा करवाता है, बल्कि घर परिवार से रोग, संकट और दोषों को दूर कर सुख शांति का प्रकाश लाता है। श्रद्धा और विनम्रता से इसे सुने और अपने कुल की दिव्य शक्ति को अनुभव करें। श्री कुलदेवता क्षमा याचना स्तोत्रम्। नमः कुलपतये नित्यं, नमः सर्वहिताय च। प्रसीद मम नाथ त्वं क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा, क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं, तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः, दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं, तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया, तदपि त्वं प्रसन्नोऽसि भक्तरक्षकदेवता। कुलदेवत देवेश शरण्यकरुणामय, अनुग्रहं प्रदास्येति वचस्ते मे मनोहरम्। दीनानाथ महायोगिन् सर्वजीवदयापरा, अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे। त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते। इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं, नमः सर्वहिताय च। प्रसीद मम नाथ त्वं क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा, क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं, तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः, दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं, तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया, तदपि त्वं प्रसन्नोऽसि भक्तरक्षकदेवता। कुलदेवत देवेश शरण्यकरुणामय, अनुग्रहं प्रदास्येति वचस्ते मे मनोहरम्। दीनानाथ महायोगिन् सर्वजीवदयापरा, अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे। त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते। इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं, नमः सर्वहिताय च। प्रसीद मम नाथ त्वं। क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया तदपि त्वं प्रसन्नोऽसि भक्तरक्षकदेवता। कुलदेवत देवेश शरण्यकरुणामय अनुग्रहं प्रदास्येति वचस्ते मे मनोहरम्। दीनानाथ महायोगिन् सर्वजीवदयापरा अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे। त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते। इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं नमः सर्वहिताय च। प्रसीद मम नाथ त्वं क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया तदपि त्वं प्रसन्नोऽसि भक्तरक्षकदेवता। कुलदेवत देवेश शरण्यकरुणामय अनुग्रहं प्रदास्येति वचस्ते मे मनोहरम्। दीनानाथ महायोगिन् सर्वजीवदयापरा अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे। त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते। इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं नमः सर्वहिताय च। प्रसीद मम नाथ त्वं क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया तदपि त्वं प्रसन्नोऽसि भक्तरक्षक देवता कुलदेवत देवेश शरण्यकरुणामय अनुग्रहं प्रदास्येति वचस्ते मे मनोहरं दीनानाथ महायोगिन् सर्वजीवदयापरा अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं नमः सर्वहिताय च प्रसीद मम नाथ त्वं क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया तदपि त्वं प्रसन्नोऽसि भक्तरक्षक देवता कुलदेवत देवेश शरण्यकरुणामय अनुग्रहं प्रदास्येति वचस्ते मे मनोहरं दीनानाथ महायोगिन् सर्वजीवदयापरा अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं नमः सर्वहिताय च प्रसीद मम नाथ त्वं क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया तदपि त्वं प्रसन्नोऽसि भक्तरक्षक देवता कुलदेवत देवेश शरण्यकरुणामय अनुग्रहं प्रदास्येति वचस्ते मे मनोहरं दीनानाथ महायोगिन् सर्वजीवदयापरा अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं नमः सर्वहिताय च प्रसीद मम नाथ त्वं। क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया तदपि त्वं प्रसन्नोऽसि भक्तरक्षकदेवता। कुलदेवत देवेश शरण्यकरुणामय अनुग्रहं प्रदास्येति वचस्ते मे मनोहरम्। दीनानाथ महायोगिन् सर्वजीवदयापरा अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे। त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते। इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं नमः सर्वहिताय च। प्रसीद मम नाथ त्वं क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया तदपि त्वं प्रसन्नोऽसि भक्तरक्षकदेवता। कुलदेवत देवेश शरण्यकरुणामय अनुग्रहं प्रदास्येति वचस्ते मे मनोहरम्। दीनानाथ महायोगिन् सर्वजीवदयापरा अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे। त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते। इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं नमः सर्वहिताय च। प्रसीद मम नाथ त्वं क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन। यद्भक्त्यभावितं मया तदपि त्वं प्रसन्नोऽसि भक्तरक्षकदेवता कुलदेवत देवेश शरण्यकरुणामय अनुग्रहं प्रदास्येति वचस्ते मे मनोहरं दीनानाथ महायोगिन् सर्वजीवदयापरा अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। नमः कुलपतये नित्यं नमः सर्वहिताय च प्रसीद मम नाथ त्वं क्षमस्व परदं प्रभो। ज्ञाता ज्ञातकृतं पापं मनसा कर्मणा गिरा क्षन्तुमर्हसि सर्वं त्वं भक्तवत्सल पार्थिव। भोलाभ्रंशवशाद्यद्य यदि पूजां न कृतव्यं तथापि कुरु मे रक्षा कुलदेव करुणानिधे। मम वंशस्य सर्वस्य त्वमेव परमेश्वरः दोषान् शेषान् निर्हृत्य सौख्यं देहि निरामयम्। अनादृत्य यदुक्तं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशु शरणागतवत्सला। अर्थकर्मनिरोधेन यद्भक्त्यभावितं मया तदपि त्वं प्रसन्नोऽसि भक्तरक्षकदेवता कुलदेवत देवेश शरण्यकरुणामय अनुग्रहं प्रदास्येति वचस्ते मे मनोहरं दीनानाथ महायोगिन् सर्वजीवदयापरा अज्ञानतस्तु यद्यत् कृतं तदक्षं कुरुष्व मे त्वत्प्रसादेन सर्वत्र सौख्यशान्तिर्विराजते इति स्तुत्वा नमस्कृत्य क्षमां याचे पुनः पुनः। श्रीकुलदेवता क्षमायाचना स्तोत्रं कुलदेवार्पणमस्तु।